उपयातानां सुदृशां कुसुमायुधबाणपातविवशानाम् अभिवाञ्छितं विधातुं कृतमतिरपिता जगाधवाममिव गगनगतं मुनिनिवहं श्रावयितुं जगिथ कुलवधूधर्मं धर्म्यं खलु ते वचनं कर्म तु नो निर्मलस्य विश्वास्यम् आगर्ण्यते प्रतीपां वाणीमेणीदृशः परं दीनाः मामा करुणा सिन्धो परित्यजेत्यतिचिरं विलेपुस्ताः तासां दुरितैर्लपितैः करुणाकुलमानसो मुरारे त्वं ताभिः समं प्रवृत्तो यमुना पुलिनेषु काममभिरन्तुम् चन्द्रकरस्यन्दलसत् सुन्दरयमुना तडान्तवीथीषु गोपीजनोत्तरीयैरापादितसंस्थरो नशीतस्त्वम् सुमधुरनर्मालपनैः करसङ्ग्रहणैश्च चुम्बनोल्लासैः गाढालिङ्गनसङ्गैस्त्वमङ्गनालोकमाकुली च कृशे वासोहरणदिने यद्वासोहरणं प्रतिश्रुतं तासां तदपि विभो रसविवशस्वान्तानां कान्तसुभ्रुवाम तथा कन्दलितघर्मलेशं कुन्दमृदुस्मेरवक्त्रपाधोजं नन्दसुतत्वां त्रिजगत्सुन्दरमुपगुह्य नन्दिता बालाः विरहेष्वङ्गारमयः शृङ्गारमयश्च सङ्गमेऽपि त्वं नितरामङ्गारमयस्तत्र पुनः सङ्गमेऽपि चित्रमिदम् राधातुङ्गपयोधर साधुपरीरम्भलोलुपात्मानम् आराधये भवन्तं पवनपुराधीश शमय सकलगदान्।